ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र द्विरुक्तप्रकरणे भवामः। द्विरुक्तप्रकरणस्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे वयं तत्र सर्वादौ तदेव उत्तरपदस्थायाः विभक्तेः आं भावो वा वक्तव्यः इति वार्तिकगतं विचारं कृतवन्तः। अत्र क्रमशः यानि उदाहरणानि सन्ति तानि उदाहरणानि अस्माभिः साधितानि। अन्योन्यं परस्परम् इतरेतरं वा इमे ब्राह्मण्यौ कुले वा भोजयतः इति। ततः तत्र उक्तं मूले यत् अत्र केचित् आमादेशो द्वितीयायाः एव भाष्यादौ तथैवोदाहृतत्वात् इति कथयन्ति। तेन स्त्रीनपुंसकयोः तृतीयादिषु पुंवदेव रूपम् इत्याहुः। नाम तृतीयादिषु पुंवदभावः एव भवति इति। पुंवत् पुंसि यथा रूपाणि भवन्ति अन्योन्यम् इत्यादिषु, अन्योन्य इति शब्दमादाय यथा रूपाणि भवन्ति तद्वत् तत्रापि भवन्ति इति। नाम द्वितीयान्ततया एव अन्यथा रूपाणि भवन्ति इति। नाम अयम् आमादेशः द्वितीयाविभक्तिसम्बद्धः एव इति। ततः तत्र अन्ये तु उदाहरणस्य दिङ्मात्रत्वात् सर्वविभक्तिनाम आदेशम् आहुः। नाम भोः भाष्ये यद् उदाहरणं प्रदत्तं तत् दिङ्मात्रभूतमेव वर्तते इति। अतः सर्वासां विभक्तीनां तत्र उदाहरणानि सम्भवन्ति अथवा सर्वविभक्तिसम्बद्धानि उदाहरणानि तत्र भवितुम् अर्हन्ति इति। ततः तत्र प्राचीनानां प्रसिद्धा काचित् कारिका अस्माभिः तत्र श्रुता पठिता। दलद्वयेटावभावः क्लीबे चादृविरहस्वमोः समासे सोरुलुप्चेति सिद्धं बाहुलकात्रयम् इत्येवम् इदं वार्तिकं पठितम्। तस्मिन् वार्तिके नाम तस्य वार्तिकस्य क्रमशः अर्थः अपि दृष्टः। नाम तत्र प्रथमं यद् वार्तिकं तत्र बहुलग्रहणं यद् कृतं तत्र बहुलग्रहणसामर्थ्यात् इदं लभ्यते इति तत्र उक्तं। ततः अग्रे तत्र उक्तं तथा हि नाम यथा अस्मिन् वार्तिके उक्तं वर्तते तद्वत् अग्रे उदाह्रियते इति, उदाहृत्य प्रदर्श्यते इति। तर्हि तत्र अन्योन्यं परस्परम् इत्यत्र दलद्वयेपि टाप् प्राप्तः इत्युक्तम्। अपि च तत्र न च सर्वनाम्नवृत्तिमात्रे इति पुंवदभावः इत्यनेन एव पुंवदभावः तत्र उच्यते, अन्यपरयोः असमासवद्भावात् इत्युक्तम्। एवं खलु। नाम तत्र अयं कश्चन पक्षः यः पूर्वपक्षः यः आरब्धः अस्ति तस्य इदानीम् अग्रे अस्माभिः पठनं कर्तव्यं वर्तते। नाम सर्वनाम्नवृत्तिमात्रे पुंवदभावः इत्यनेन एव उभयत्रापि नाम पूर्वोत्तरपदद्वयं नाम पूर्वोत्तरपदद्वयं यद् भवति, नाम पूर्वं पदम् उत्तरपदं च यद् भवति तत्र पूर्वोत्तरपदयोः तावभावः
नाम पुंवद्भावं कृत्वा टाबभावः सर्वनामवृत्तिमात्रे पुंवद्भावः इत्यनेन भवितुं नार्हति। कुतः? यतोहि तत्र पूर्वस्य एव इदम् इत्युक्तम्। अतः तदेव तत्र अयं वस्तुतः विषयः अग्रे पठनीयः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। तदेव नाम कारिका या प्राचीना तस्याः व्याख्यानपरतया एव पङ्क्तयः पठितः। क्लीब इति अन्योन्यम् इत्यादौ अद्रादेशविरह इत्यर्थः। समासे सोरिति कृतद्वित्वस्य अन्येन समासे पूर्वखण्डस्थस्य इत्यर्थः इति तत्र उक्तं। तदनन्तरं तथा हीति यथेदं स्पष्टं भवति तथा उदाहृत्य प्रदर्श्यते इति। तदनन्तरं कश्चन पूर्वपक्षः तत्र उपस्थापितः। कथं? ननु पूर्वदले सर्वनामवृत्तिमात्रे पुंवद्भावः इति पुंवत्वेन एव पुंवत्वे नाम टाब् निवृत्तेः सिद्धत्वात् तद्विषये बहुलग्रहणं नादर्तव्यम् इत्याशङ्क्य निराकरोति इति। एवं खलु? नाम पूर्वपदं यद् वर्तते तत्र तु टापः निवृत्तिः पुंवद्भावात् भविष्यत्येव। केन? सर्वनाम्नवृत्तिमात्रे पुंवद्भावो वक्तव्यः इत्यनेन। वा न वा? तर्हि तस्य निवृत्तौ सत्यां पुनरपि प्रकृते टापग्रहणं कर्तव्यम् इति नास्ति भोः। क्षन्तव्यः। आम्, सत्यं सत्यं। टाबभावः इति वार्तिके कारिकायां वक्तव्यमिति नास्ति भोः इति पक्षः उपस्थापितः इति। एतावांश्च विषयः अस्माभिः गतपाठे पठितः। अयं प्रकरणस्य अस्य षष्ठः पाठः प्रवृत्तः। अधुना द्विरुक्तप्रकरणस्य अस्य अस्माकं क्रमे तत्र सप्तमः पाठः अग्रे भवति आरब्धः। समीचीनम्। अतः तत्र अग्रे उच्यते न चेति। मूले उक्तं खलु न च सर्वनाम्नः वृत्तिमात्रे इति। पुंवद्भावः तदेव कथयति। सर्वनाम्नवृत्तिमात्रे इति पुंवद्भावस्य अत्र न प्रसक्तिरिति। क्व? अन्योन्यं परस्परम् इत्यादिषु इति प्रयोगद्वये इत्यस्य अत्र प्रसक्तिरेव न भवति। कुतित्यताः नाम किमर्थं? कथमिदमुच्यते? एवं खलु? अन्यपरयोरिति मूले पश्यन्तु। अन्यपरयोः असमासवद्भावात्। एवं खलु? तत्र पूर्वमुक्तं खलु? तत्रैव कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्ये समासवच्च बहुलं बहुलग्रहणात् अन्यपरयोर्न समासवत्। नाम अनयोः समासवद्भाव एव न भवति। समासवद्भाव एव नास्ति तर्हि तु सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति न प्रवर्तते। यतः वृत्तिः नास्ति, द्वित्वमिति वृत्तिः नास्ति। अस्मिन् विषये अग्रे कथयिष्यते। पश्यन्तु किं कथयति व्याख्याता। समासवच्च बहुलम् इति समासवत्वम् इतरशब्दमात्रविषयं। नाम इतरशब्दस्य एव समासवद्भावः तत्र उच्यते। तत्र उक्तं खलु इतरशब्दस्य तु नित्यम् इत्युक्तं। कथयति? न तु अन्यपरशब्दविषयम् इति प्रागुक्तमित्यर्थः। अन्यशब्दविषयं परशब्दविषयं तु नास्ति इति पूर्वम् उक्तं वर्तते अस्माभिः। एवं खलु? अग्रे उच्यते ननु मास्तु समासवत्वं। तथापि सर्वनाम्नवृत्तिमात्रे पुंवद्भावः इति पुंवत्वं दुर्वारं। नाम समासवद्भावः यदि न क्रियते चेदपि प्रकृते पुंवत्वं नाम पुंवद्भावः भवितुम् अर्हत्येव खलु? कथयति? द्विर्वचनस्य वृत्तित्वात् इत्याशङ्क्य निराकरोति। नाम द्विर्वचनमपि काचित् वृत्तिरेव वर्तते खलु? अतः
तेन द्वित्वमुच्यते, तेन पुंवदभावः उच्यतां, समास सर्वनाम्नो वृत्तिमात्रपुंवदभावः वक्तव्यः इति शङ्क्यते। परन्तु तत्र उच्यते, भोः इदं द्वित्वं वृत्तिः नास्ति, या वृत्तयः अस्माभिः परिगणिताः तासु नान्तर्भवति इति। अतः उच्यते किं द्विर्वचनस्य वृत्तित्वात् इत्याशङ्क्य निराकरोति, न च द्विर्वचनमेव वृत्तिरिति। मूले पश्यन्तु, न च द्विर्वचनमेव वृत्तिः, नाम दुर्वचनम् इति यद् वर्तते तदेव वृत्तिः इति न शङ्कनीयं। कथयति अग्रे, कृतद्धितसमासैकशेषसनाद्यन्तधातुरूपाः पञ्चवृत्तयः। भोः इमाः पञ्चवृत्तयस्तत्र परिगणिताः वर्तन्ते वा न वा इति परिगणनात् इति भावः। इत्येवं रीत्या परिगणनं तत्र कृतं वर्तते इति। एवं खलु तेषु नाम पञ्चवृत्तयः, तासु पञ्चवृत्तिषु पञ्चवृत्तयः याः परिगणिताः तासु नान्तर्भवन्ति। द्वित्वम् इत्याख्या वृत्तिः, क्षन्तव्यः, द्वित्वम् इति वृत्तिषु नान्तर्भवति। कथयति, द्विर्वचनस्य वृत्त्यन्तर्भावे बाधकमाः, नाम द्विर्वचनं वृत्तौ नान्तर्भवति, अथवा वृत्त्यन्तर्भावे द्विर्वचनस्य बाधकं किं भवति, अथवा तादृशं ज्ञापकं किं भवति, तद् आह तत् कथयति यां यामिति। तत्र कथयति, माघः, महाकवि माघः यः वर्तते तस्य पङ्क्तिः उच्यते, यां यां प्रियः प्रैक्षत कातराक्षी सा सा इत्यादौ अतिप्रसङ्गात् इति। कोऽभिप्रायः, कथयति अग्रे, द्विर्वचनस्य वृत्त्यन्तर्भावे, नाम वृत्तौ यदि दुर्वचनमपि अन्तर्भूतं स्यात्, यां यां प्रियः प्रैक्षत कातराक्षी सा सा ह्रिया नम्रमुखी बभूव इति समग्रां श्लोकपङ्क्तिं लिखति। इत्यत्र श्लोके यां याम् इत्यत्र सा सेति इत्यत्र च सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इति पूर्वखण्डस्य पुंवत्वं स्यात् इत्यर्थः। एवं खलु, तापश्च निवृत्तिः स्यात्। अतः यद्यां प्रियः प्रैक्षत कातराक्षी तत्सा इत्येवं रीत्या तर्हि प्रयोक्तव्यं स्यात्, परन्तु तथा न प्रयुक्तं कविना। एवं खलु, कविना तथा तु न प्रयुक्तं खलु। अतः एतादृशप्रयोगद्वारा ज्ञायते यत् द्वित्वं वृत्तौ नान्तर्भवति। तदेव कथयति अग्रे, इत्यत्र श्लोके यां याम् इत्यत्र सा सेति सा इत्यत्र च सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इति पूर्वखण्डस्य पुंवत्वं स्यादित्यर्थः। तर्हि अत्र भवन्तः चिन्तयेयुः, भोः माघः कः? कविना तथा प्रयुक्तम्, अतः एवम् उच्यते वा? नाम कविना तत्र द्वित्वे सति पुंवदभावः न कृतः इति कृत्वा तत्र द्वित्वम् इति वृत्तौ नान्तर्भवति इति निर्णयः स्वीक्रियते बहुद्भिः। कथमिदं व्याकरणशास्त्रीयं किमपि ज्ञापकमस्ति वा, अथवा वचनमस्ति वा इत्येतत् बालमनोरमाकारः अथवा अत्र ग्रन्थकारः तद्विषये अग्रे कथयेत् न ज्ञायते, द्रष्टव्यं। तत्त्वबोधिन्यां तु उक्तं, पश्यन्तु किं पश्यन्तु, अतिप्रसङ्गादिति। ततः अग्रे पश्यन्तु, तथा च एकशेषप्रतिबन्धात् द्विर्वचनस्यापि वृत्तित्वम् आश्रित्य तद्बलेन पुंवदभावो न शङ्क्यो लक्ष्यविरोधात्। कारकञ्चेद्विजानीयात् यां यां मन्येत सा भवेत् इति अकथितञ्च सूत्रस्थ यां याम् इति भाष्यप्रयोगविरोधात् चेति भावः।
भाष्ये उक्तमस्ति अकथितञ्च इति भाष्ये प्रयोगः वर्तते, भाष्यकारस्य प्रयोगः वर्तते। किं कारकं चेद् विजानीयात् यां यां मन्यते सा भवेत्, यां यां मन्येत सा भवेत्। तर्हि यां याम् इति तत्र द्वित्वं प्रयुक्तं वर्तते। यदि द्वित्वमपि वृत्तौ अन्तर्भाव्येत अथवा अन्तर्भवेत् द्वित्वमपि, तर्हि वृत्तौ अन्तर्भावात् तत्र भाष्यकृतापि तत्र पुंवद्भावः वक्तव्यः, सर्वनामवृत्तिमात्रपुंवद्भावो वक्तव्यः। अतः यां याम् इति वक्तव्ये यद्याम् इति वक्तव्यं। नाम प्रथमं याम् इति यद् वर्तते तस्य पुंवद्भावत्वेन आम् यः याम् इति वक्तव्यं, यद्याम् इति न यः याम्। एवमेव माघेनापि यः याम् इति वक्तव्यं, सहसा इति च वक्तव्यं। परन्तु तथा प्रयोगः न दृश्यन्ते, न च भाष्ये तथा प्रयोगः वर्तते, न च तत्र कविना तथा प्रयुक्तं वर्तते। एवं खलु। अतः तत्र इति अभिप्रायः अस्ति मूलकारस्य वचनस्य। नाम माघः यः अत्र उदाहृतः, नाम माघवचनम् अत्र यत् प्रस्तुतं तस्य अयमभिप्रायः अस्माभिः अवगन्तव्यः इति भावः। समीचीनं। ततः अग्रे कथयति क्लीते इति जातमस्ति, क्लीबे इति कुर्वन्तु। मम पुस्तके कश्चन टङ्कणदोषः, क्लीबे इति अस्ति। क्लीबे च अड्डविरहः, नाम तदेव श्लोकस्य अथवा कारिकायाः एव इदं व्याख्यानं खलु प्रचलति। अतः तत्र कथयति क्लीबे च अदृढविरहः इत्यस्य उदाहरति, नाम इत्यस्य उदाहरणं प्रस्तौति। किम् अन्योन्यम्, एवं खलु। पश्यन्तु, अन्योन्यम् इतरेतरम् इत्यत्र च अड्डतरादिभ्यः पञ्चभ्यः इति अदृढ प्राप्तः, तस्य निवृत्तिः भवति। अतएव अन्योन्यम् इति रूपम् अस्माभिः पठितम्। इतरेतरम् इति च पठितम्, अन्यथा अन्योन्यत् इति वक्तव्यं स्यात्, इतरेतरत् इति च वक्तव्यं स्यात्। परन्तु तथा उक्तं वा न खलु, तथा तु नोक्तम्। एवं किल। अतः बहुलग्रहणादेव इदमपि तत्र लभ्यते। समीचीनं। ततः अग्रे उच्यते, विशेषाः केचन उच्यमानाः वर्तन्ते पुनरपि। ननु समासे सोरलुक्चेति कथं, कारिकायां पश्यन्तु, तृतीयः पादः उक्तः खलु, समासे सोरलुक्च इति। समासे सोरलुक्च इति कथं, कुतः कथ्यते, अन्यपरशब्दयोः समासवत्वाभावात्। अन्यशब्दः यः वर्तते, परशब्दश्च यः वर्तते, तयोः तु समासवत्वमेव न भवति वा न वा। समासवत्वाभावात् इत्याशङ्क्य कृतद्वित्वस्य अन्येन समासे पूर्वखण्डस्थस्य, नाम यस्य द्वित्वं कृतं भवति खलु, तस्य द्वित्वसमुदायस्य केनचन अन्येन पदेन सह यदा समासः क्रियते तदा तु समासकोटौ प्रविशति एव तद्द्वित्वम्। द्वित्वे दलद्वयं भवति खलु, अन्योन्यं परस्परम् इत्यत्र समासः नास्ति, अङ्गीकुर्मः, निषेधः कृतः वर्तते। परन्तु इदं अयं द्वित्वसमुदायः यदा अन्येन केनचन पदेन सह अर्थः समर्थसुबन्धेन सह समस्यते तदा तत्र सोर्लुक् अपेक्षितः। तदर्थं तदपि बहुलग्रहणादेव लभ्यते। कथयति पश्यन्तु, अन्यपरशब्दयोः
अन्यपरशब्दयोः समासवत्वाभावात् इत्याशङ्क्य कृतद्वित्वस्य अन्येन समासे पूर्वखण्डस्थस्य सोरलुग् इति पूर्वखण्डः यः वर्तते तस्य सोः अलुक् भवतु तदर्थम् अभिप्रेत्य तथैव उदाहरति। नाम तथा तद् अयमर्थः यः बहुलग्रहणात् बहुग्रहणात् लभ्यते, अतः तत्र तथैव उदाहरति, नाम तथैव उदाहरणं प्रस्तौति इति भावः। किम् अन्योन्यसंसक्तमिति। अन्योन्यसंसक्तं कथयति अन्योन्येन संसक्तम् इति तृतीयासमासः भवति अत्र। अन्योन्येन इत्यत्र तु समासः नास्ति, परन्तु द्वित्वसमुदायस्य अन्येन पदेन सह समासः वर्तते। तद् अन्यपदं किं संसक्तम् इति वर्तते। कर्तृकरणे कृतः बहुलम् इत्यनेन समासः, तृतीयासमासः। एवं खलु। तर्हि अत्र तदेव कारिकायाम् उक्तं खलु समासे सोरलुक् चेति, नाम समासे पूर्वखण्डस्य सोः अलुक् भवति अत्र संसक्तं। तर्हि अन्योन्य इत्यत्र पूर्वखण्डः, नाम द्वित्वे अपि पूर्वखण्डं यद् वर्तते अन्य इति तस्य अमः सु इति आदेशः खलु कृतः, सुपः सुर्वक्तव्यः इति पूर्वं पठितं खलु। अतः तस्य लोपः न भवति, तस्य अलोपः अत्र बहुलग्रहणसामर्थ्यात् लभ्यते। अतः अन्योन्यसंसक्तम्। एवं खलु। अन्योन्यसंसक्तम् अहस्त्रियामम् इति अन्यः प्रयोगः। एकः प्रयोगः अन्योन्यसंसक्तम् इति, पुनः अहस्त्रियामम् इति च अपरः प्रयोगः वर्तते। एवं खलु। तत्र कथयति विग्रहं, नाम अहस्त्रियामम् इत्यस्य विग्रहं कथयति। अहश्च त्रियामा च इति समाहारद्वन्द्वः वर्तते। अहश्च त्रियामा च कथयति अहश्च रात्रिश्च अन्योन्येन संयुक्तम् इत्यर्थः इति। अन्योन्यसंसक्तम् अहस्त्रियामम्, नाम अहः दिनं यद् वर्तते, रात्रिः च या वर्तते इत्येतद्वयम् अन्योन्येन संयुक्तं वर्तते। आहत्य वाक्यस्य अर्थः भवति अन्योन्यसंसक्तम् अहस्त्रियामम्, अर्थः उच्यमानं वर्तते। अहस्त्रियामम् इत्यत्र तु समाहारद्वन्द्वः वर्तते, तदुक्तमेव। त्रियामा नाम रात्रेः नाम भवति, त्रियामा। अतः समाहारद्वन्द्वकारणात् तत्र नपुंसकलिङ्गत्वम् एकवचनं च श्रूयते। अहस्त्रियामं नाम इदम् अहस्त्रियामं यद् वर्तते तद् अन्योन्यसंसक्तं वर्तते इति। तत्र अन्योन्यसंसक्तम् इत्यत्र अन्योन्यम् इत्यस्य अन्योन्येन इत्यस्य द्वित्वस्य अन्येन इति खलु तत्र विग्रहः क्रियते। पूर्वं टा स्थाने सुर् वक्तव्यः, सुः भवति। अतः अन्योन्येन संसक्तम् इत्यत्र तदेव प्राक्तनं यद् वर्तते टान्तं तस्य तत्र अलुक् बहुलग्रहणात् लभ्यते इति वार्तिके समासे सोरलुक् चेति इत्यस्य अभिप्रायः। यथा टा स्थाने सुः तत्र विहितः वर्तते, तस्य च समासे अपि लुक् नापेक्षितः इत्येतदर्थं तत्र इदं वक्तव्यमिति भावः। एवं किल। एवमेव प्रयोगः दृश्यते अन्योन्याश्रयः। कथयति अन्योन्यस्य आश्रयः इत्येवं षष्ठीसमासः तत्र भवति। एवं खलु। अतः अन्योन्यस्य आश्रयः अन्योन्याश्रयः इत्युच्यते। वा न वा? तर्हि अत्रापि पश्यन्तु, अन्योन्यस्य इत्यत्र षष्ठी भवति। अन्यस्य तत्र पूर्वं यद् वर्तते अन्यस्य द्वित्वकरणानन्तरं तत्र
तस्य ङसः सुर् भवति, सुप्रत्ययः भवति, तस्य च समासः भवति, नाम अन्योन्येन अन्योन्यस्य आश्रयः इत्यत्र षष्ठीसमासपक्षे स्वधातुप्रातिपदिकव्यतिरेकेन यदा लुक् प्राप्तः भवति तदा प्रथमः यः अन्योन्य इत्यत्र अन्यो इति नाम सुः यः दृश्यते, यस्य उत्वानन्तरं पूर्वरूपादिकञ्च विधाय ओरूपेण श्रवणं जायमानं वर्तते। एवं खलु, तस्य अलुक् वक्तव्यः, अलुक् च भवति, अतः एव अन्योन्याश्रयः इति प्रयोगः सिद्धः भवति। एवं खलु, अतः तदर्थं तदिदमपि बहुलग्रहणसामर्थ्यात् लभ्यते। अग्रे कथयति परस्पराक्षिसादृश्यम्, अन्यदपि उदाहरणं दत्तं वर्तते। परस्पराक्षिसादृश्यम् कथयति अक्षणासादृश्यम् अक्षिसादृश्यं नाम विग्रहं कथयति। मम सविधव्याख्यायां परस्यराक्षिसा इति जातं वर्तते, नाम परस्पर इति वक्तव्ये परस्यर इति जातं वर्तते, अतः तत्र दोषः अस्ति, परिष्करणीयः, परस्पराक्षि इत्येव वक्तव्यं। यदि भवतां पुस्तके सम्यक् अस्ति तर्हि क्लेशो नास्ति। सम्यक्, तर्हि परस्पर अक्षिसादृश्यमिति विग्रहः उक्तः, नाम अर्थः उक्तः अक्षणासादृश्यम् इति, तर्हि परस्परस्य अक्षिसादृश्यम् इति विग्रहः क्रियते। तर्हि अत्रापि परस्पराक्षिसादृश्यं नाम द्वित्वे पूर्वखण्डः यः वर्तते तत्र विद्यमानः यः सुः तस्य अलुक् भवति, अत एव परस्पराक्षिसादृश्यमिति श्रूयते। अन्यथा परपराक्षिसादृश्यम् इति भवति स्म, अन्यान्याश्रयः इति भवति स्म, अन्यान्यसंसक्तम् इति च भवति स्म। अनिष्टानि तानि रूपाणि, इष्टानि तु अन्योन्यम्, अन्योन्यसंसक्तम्, अन्योन्याश्रयः, परस्पराक्षिः। अग्रे कथयति अपरस्परैः इति कथयति न परस्परे अपरस्परे तैः अपरस्परैः कथयति तैः इति विग्रहे येषु कृतद्वित्वेषु समासावयवेषु नञ् समासः अस्ति खलु अत्र, न परस्परे अपरस्परे तैः अपरस्परैः नया समासः वर्तते। एवं किल, कथयति पूर्वखण्डस्य सुबादेशस्य सोर्लुक् प्राप्तः इत्यर्थः। येषु नाम येषु सर्वेषु अपि प्रयोगेषु ये मूले उक्ताः अन्योन्यसंसक्तम् अन्योन्याश्रयः परस्पराक्षिसादृश्यम् अपरस्परैः इत्येतेषु सुबादेशस्य सोर्लुक् प्राप्तः इत्यर्थः। सुभावविधानं तु अन्योन्यम् इत्यादौ असमासे चरितार्थम् इति भावः। एवं खलु, नाम सुभावविधानं यद् कृतं वर्तते, नाम सुपः सुर्वक्तव्यः, तत्तु अन्योन्यम् इत्यादौ असमासे चरितार्थम् इति भावः। नाम असमासे तस्य प्रयोजनम् अस्त्येव, परन्तु समासे अपि पूर्वपदस्य यः सुः तस्य लोपः प्राप्यमाणः आसीत्, सोऽपि नापेक्षितः इति तत्र उक्तम्। एवं खलु, कथयति ननु बहुलग्रहणात् एतत् समाधेयम् इत्यत्र किं प्रमाणं भोः? एवं किल, यत् पूर्वं यद् वार्तिकमस्माभिः पठितं, किं कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्ये समासवच्च बहुलम् इत्यत्र बहुलग्रहणादेव इदं सर्वं लब्धं खलु इति उच्यमानम् अस्ति खलु। तत्र प्रमाणं किं? प्रमाणं किमपि अस्ति वा? तदेव कथयति किं प्रमाणम् इत्यतः प्रकृतवार्तिकेति मूले पश्यन्तु। ततः पूर्वं मूले किमपि अन्यदुक्तं वा? अपरस्परैः इत्यादौ सोर्लुक् च प्राप्तः सर्वं बाहुलकबलेन समाधेयम्। एवम्
तद् पठितमेव, परन्तु मूलपङ्क्तिः न पठिता, नाम तस्याः आवृत्तिः न कृता, पठनं न कृतं, तस्य अर्थस्तु पठितः। नाम सर्वं बहुलग्रहणबलेन बाहुलकबलेन समाधेयं, नाम बाहुलकबलादेव तत्र कर्मव्यतिहारे सर्वनाम्नो द्वे वाच्य समासवच्च बहुलम् इत्यत्र समासवच्च बहुलम् इत्यत्र बहुलग्रहणं यत् कृतं वर्तते तद् बहुलग्रहणसामर्थ्यादेव इदं सर्वं साधनीयम् इति भावः। समीचीनं। ततः तत्र तदेव बहुलग्रहणात् एतत् समाधेयम् इत्यत्र प्रमाणं किम् इति पृच्छमानम् अस्ति। कथयति प्रकृतवार्तिके इति मूले पश्यन्तु, प्रकृतवार्तिकभाष्योदाहरणं स्त्रियाम् इति सूत्रे अन्योन्यसंह्रयं त्वेतत् इति भाष्यं चात्र प्रमाणम् इति। नाम स्त्रीनपुंसकयोः उत्तरपदस्थाया विभक्तिनां भावो वा वक्तव्यः इति प्रकृतवार्तिके अन्योन्यम् इमे ब्राह्मण्यौ इति इतरेतरम् इमे कुले इति चोदाहरणात् दलद्वयेटावभावः क्लीबे चादुलविरहस्मोः इति विज्ञायते। एषः नियमः ज्ञातः भवति। सम्यक् अग्रे गच्छति। स्त्रियाम् इति सूत्रे अन्योन्यसंश्रयं त्वेतदिति भाष्यप्रयोगात् समासे सोर्लुग् इति विज्ञायते इत्यर्थः। तर्हि प्रयोगाः दृश्यन्ते, अस्मदृषीणामेव प्रयोगाः तत्र दृश्यन्ते। तेषां प्रयोगाः दृश्यन्ते चेत् तत्र तेषां साधनाय प्रकृतिबहुलग्रहणमेव खलु आश्रयणीयं वा न वा इति अस्मिन् सिद्धान्ते, अखिलेपि सिद्धान्ते विशेषः भवति। नाम त्रयाणां वार्तिकानाम् अत्र वस्तुतः मिश्रितं पर्यालोडनम् अस्माभिः कृतं। कर्मव्यतिहारे सर्वनाम्नो द्वे समासवच्च बहुलम्, असमासवद्भावे पूर्वपदस्य सुपस्सुरु वक्तव्यः, स्त्रीनपुंसकयोरुत्तरपदस्थायाः विभक्तेः आं भावो वा वक्तव्यः इति। सम्यक्। तत्र बहुलग्रहणसामर्थ्यादेव दलद्वयेटावभावः क्लीबे चादलविरस्वमोः समासे सोर्लुक् चेति सिद्धं बाहुलकात्रयम् इति लभ्यते इति अस्माभिः ज्ञातं पठितं च। समीचीनं। ततः अग्रे अग्रिमं सूत्रम् अधुना प्रविशामः। सूत्रं वर्तते एवम्। अकृच्छ्रे प्रियसुखयोरन्यतरस्याम् इति भवति। एवं खलु। तत्र सूत्रस्य विग्रहो ज्ञेयः। तत्र सर्वादौ पदच्छेदं पश्यामः। अकृच्छ्रे इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तम् इदं पदं तत्र भवति। सम्यक्। प्रियसुखयोः इति च इदमपि सप्तम्यन्तं भवति। सप्तमी विभक्तेः द्विवचनान्तम् इदं भवति। एवं खलु। ततः तत्र अन्यतरस्य इति विभक्तिप्रतिरूपकं किञ्चन अव्ययं भवति। सम्यक्। ततः
अत्र अकृच्छ्रे न कृच्छ्रम् अकृच्छ्रम् एवं रीत्या नैतत्पुरुषः अवगन्तव्यः तस्मिन् अकृच्छ्रे। प्रियसुखयोः इत्यत्र तु इतरेतरयोगद्वन्द्वः। प्रियञ्च सुखञ्च प्रियसुखे तयोः प्रियसुखयोः। षष्ठीविभक्तेः द्विवचनान्तमिदं रूपं भवति। सम्यक्। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। कर्मधारयवदुत्तरेषु इत्यस्मात् कर्मधारयवद् इत्यनुवर्तते। सर्वस्य द्वे इत्यस्य तु अधिकारः अस्ति एव। सम्यक्। ततः अग्रे उच्यते व्याख्यात्रा कृच्छ्रं कष्टं। कृच्छ्रशब्दस्य अर्थः उच्यमानः वर्तते। कृच्छ्रं कष्टम् अकृच्छ्रम् अनायासः नाम कष्टाभावः अनायासत्वं वा। तस्मिन् वर्तमानयोः प्रियसुख इत्यनयोः द्वे वा स्तः। अकृच्छ्रार्थे अपि च तत्र अकृच्छ्रे नैव किमुक्तं तस्मिन् वर्तमानयोः प्रियसुख इत्यनयोः नाम अकृच्छ्रार्थे यः सुखशब्दः यः प्रियशब्दः सुखशब्दश्च तयोः द्वे वा स्तः नाम विकल्पेन द्वित्वं भवति एवं किल। मूले तावत् साक्षात् उदाहरणमुच्यमानं वर्तते प्रियप्रियेण ददाति इति इत्यस्ति खलु। कोऽर्थः नाम कश्चन प्रेमभावेन वस्तुनः प्रदानं करोति अनायासं नाम विना क्लेशम्। अकृच्छ्रार्थः तत्र खलु अपेक्षितः। विना क्लेशं तत्र धनं ददाति स्वकीयं वस्तु ददाति। नाम अत्यन्तं निर्धनः कश्चन वर्तते तथापि तस्य सविधे विद्यमानं यत्किमपि वस्तु यद्वर्तते तद् अनायासेन ददाति। यतः श्रीराममन्दिरनिर्माणं जायमानं वर्तते तत्र केचन निर्धनाः अपि विना क्लेशभावं मनसि अस्थापयित्वैव वस्तुनः दानं कुर्वन्ति। तस्य तत् प्रियं भवति चेदपि सः ददाति नाम अक्लेशेन ददाति प्रियप्रियेण ददाति। तर्हि इति वा प्रयोगः भवति पक्षे प्रियेण ददाति इति वा तत्र प्रयोगः भवितुम् अर्हति। सुखशब्दोऽपि वर्तते तस्य उदाहरणमग्रे दत्तं सुखसुखेन ददाति सुखेन वा विकल्पेन खलु इदं द्वित्वम् अतः पक्षे सुखेन ददाति इत्यपि वक्तुं शक्नुमः। सुखसुखेन ददाति इति तु भवत्येव। सम्यक्। ततः अग्रे उच्यते कर्मधारयवद्भावादिति। मूले पश्यन्तु द्विर्वचने कर्मधारयवद्भावात् सुपोलुकि तदेव वचनम्। पश्यन्तु नाम कर्मधारयवदुत्तरेषु इति अधिकारादिति भावः। नाम अस्य अभिप्रायः कः कस्य द्विर्वचने कर्मधारयवद्भावात् सुपोलुकि तदेव वचनम्। अर्थात् प्रकृतिप्रियेण इति खलु भवति द्वित्वावस्था। प्रियेण इति वस्तुतः भवति प्रियेण ददाति प्रियटा इति भवति तस्य द्वित्वं विधीयते नाम प्रियेण इति क्रियते द्वित्वं भवति। कर्मधारयवद्भावः अत्र कृत एव वर्तते। कर्मधारयवद्भावः कृतश्चेत् तर्हि कर्मधारये समासे यत् कार्यं भवति तदपि यत्र भवति। कर्मधारये समासधर्मः अपि यत्र प्रविष्टः भवति। अतः स्वोधातुप्रातिपदिकयोः इत्यनेन सुपः लुक् भवति नाम उभयत्र टा यः विद्यमानः वर्तते तस्य लुक् भवति। कथयति तदेव वचनम् अर्थात् समासः भवति समासानन्तरं पुनः तदेव वचनं नाम टा वचनं टा विभक्तिवचनम् अथवा टा विभक्तिरेव तत्र आगच्छति इति भावः। एवं खलु। अतः तत्र
प्रियप्रियेण इत्येव प्रयोगः अस्माकं सविधे उपलब्धो भवति इति भावः। एवं खलु इति पङ्क्तेः आशयः। अग्रे कथयति समासवच्च बहुलम् इत्यतः समासवत् इत्यनुवृत्तिस्तु न शङ्क्या। वार्तिके उक्तं खलु समासवच्च बहुलं ततः समासवत् इति अनुवृत्तिस्तु ततः आगन्तुं न शक्यते। कुतः? तस्य वार्तिकस्थत्वात्। वार्तिके विद्यमानं पदं सूत्रे अनुवृत्तिं न भजते। सूत्रगतं पदमेव सूत्रेषु अनुवर्तते। कुतः? भिन्नकर्तृकत्वात्। कथयति एवञ्च प्रियेण इत्यस्य सुखेन इत्यस्य च द्वित्वे सति कर्मधारयवत्वात् नाम कर्मधारयवद्भावः एव अत्र लभ्यते। तत्र पूर्वं कर्मधारयवदुत्तरेषु इति अधिकारः कृत एव अस्ति। कथयति कर्मधारयवत्वात् सुपोः तृतीया एकवचनयोः लुकि। एवं खलु पुनः समुदायात् तृतीया एकवचनम् इति फलितं। समुदायात् पुनः अत्र तृतीया विभक्तेः एकवचनम् एव आयाति इति मूले या पङ्क्तिः उक्ता द्विर्वचने कर्मधारयवद्भावात् सुपो लुकि इति तदेव वचनं नाम तदेव वचनम् अत्र भवति इति फलितं नाम इति अर्थः अत्र फलितो भवति इति। सम्यक् मूले इतोपि उक्तम् अर्थः स्पष्टता कृता अस्ति। अतिप्रियमपि वस्तु अनायासेन ददाति इत्यर्थः। तस्य अतिप्रियं वर्तते, अतीव तस्मिन् वस्तुनि तस्य अनुरागः, तथापि अनायासेन ददाति। तत्र कष्टं नानुभवति, अस्तु स्वीकरोतु इति। समीचीनम् इति तत्र अस्य कश्चन विशेषः भवति। नाम अस्मिन् सूत्रे विशेषः एतावान् भवति। इदानीं वयम् अग्रिमं सूत्रमत्र पठामः। अग्रिमं सूत्रं भवति यथा स्वे यथा यथम् इति। सूत्रस्य पदपरिचयः आदौ भवतु। यथा स्वे इति सप्तम्यन्तं पदं भवति। यथा यथम् इति प्रथमान्तं पदं भवति। एवं खलु तत्र उभयोः अपि पदयोः विषये अस्माभिः ज्ञातव्यं वर्तते। यद्यपि अत्र प्रयोगः यथा यथम् इति साधनीयः वर्तते, परन्तु कस्मिन् अर्थे? यथा स्वे इति अर्थे साधनीयः वर्तते। यथा स्वं, यथा स्व इति शब्दस्य सप्तम्यन्तं तत्र वर्तते। तत्र कथं विग्रहः वर्तते इति अयं विषयः अनुपदमेव अग्रे स्फुटीभविष्यति। यद्यपि प्रयोगः कः साधनीयः? यथा यथम् इति प्रयोगः साधनीयः वर्तते। अस्तु पश्यामः व्याख्याता किं कथयति। प्रकृते कस्यचित् अनुवृत्तेः अपेक्षा अस्ति वा? कर्मधारयवदुत्तरेषु इत्यस्मात् कर्मधारयवत् इत्यनुवर्तते। सर्वस्य द्वे इति अधिकारश्च अत्र सम्बध्यते। एवं खलु अतः प्रकृते तत्र कथयति वीप्सायाम् इति मूले पश्यामः। यथा स्वम् इति वीप्सायाम् अव्ययीभावः पश्यन्तु, विग्रहं स्वयमेव कथयन् अस्ति। वीप्सा च नाम का भवति इति अस्माभिः तत्र पूर्वं पठितमेव वर्तते, वा न वा? तत्र तदेव कार्त्स्येन सम्बन्धः इति पूर्वं पठितमेव अस्ति किल।
अतः प्रकृते अव्ययीभावसमासः वर्तते वीप्सायां। वीप्सा च यथार्थो भवति खलु इति अस्माभिः अव्ययीभावप्रपञ्चने पठितं। किं कथं तत्र तदेव अव्ययं विभक्तिसमीपसंवृद्धिवृद्ध्यर्थाभावात्यया पश्चात् भावात्यया सम्प्रतिशब्दप्रादुर्भावपश्चाद्यथा यथार्थाः तत्र चत्वारः। तेषु वीप्सापि एकः अर्थः। कार्त्स्येन सम्बन्धः वीप्सा। तर्हि तत्र अर्थं प्रति प्रत्यर्थम् इति उदाह्रियते स्म खलु। तर्हि प्रकृते अपि स्वं प्रति यथा स्वम् एवं खलु। पदार्थानतिवृत्तिः इति तु भिन्नः आसीत्, तत्र भिन्नम् उदाहरणमासीत्। एवं खलु। वीप्सायां नाम परन्तु मूले उक्तं खलु यथा स्वमिति वीप्सायाम् अव्ययीभावः। वीप्सायाम् अव्ययीभावः चेत् विग्रहः कथम् एवं खलु। वस्तुतः स्वं प्रति विग्रहः कर्तुं न शक्यते। तर्हि तु प्रत्यर्थं प्रति इत्यस्य तत्र अन्तर्भावः भवेदेव। अतः यः स्वः एवं तत्र विग्रहः कर्तव्यः। यः स्वः यथा स्वं। यदि यथा इत्यनेन समासः तत्र विधेयः तर्हि यः स्वः यथा स्वम् इत्येवम् एव तत्र विग्रहः वक्तव्यः। एवं किल। अस्तु, कथयति अग्रे। कार्त्स्येन सम्बन्धः वीप्सा इत्युक्तं। कथयति स्वशब्दार्थगतकार्त्स्न्ये। कार्त्स्न्ये नाम तदेव समग्रता। नाम स्वशब्दस्य यः अर्थः भवति तदर्थगत यत् कार्त्स्न्यं भवति तत् कार्त्स्न्ये द्योत्ये यथा शब्दस्य स्वशब्देन अव्ययीभावः इत्यर्थः। तर्हि यथा शब्दः यः भवति तस्य स्वशब्देन सह अव्ययीभावो भवति इति। सम्यक्। आम्, तर्हि अग्रे उच्यते नाम अयं यथास्वम् इत्यस्य शब्दस्य अर्थः उक्तः। कथयति कृत्सनश्चासौ स्वश्च अश्वपदविग्रहः। कृत्सनश्चासौ स्वश्च यथा स्वे इत्यत्र। आम्, तर्हि एवम् अत्र विग्रहः कर्तव्यः भोः। कृत्स्नश्चासौ स्वश्च इति अश्वपदविग्रहः नित्यसमासत्वात्। नाम नित्यसमासः अत्र भवति, अतः अत्र अश्वपदविग्रहः एवं वक्तव्यः। कस्य विषये एषा चर्चा सर्वापि प्रचलति? यथा स्वशब्दस्य विषये। यथा स्वे यथा यथम् इति उदाहरणं भवति इति रूपं भवति इति तु पश्चात् पठनीयं वर्तते। कथयति स्वशब्दस्तु आत्मा आत्मीयज्ञातिधनवाची। स्वशब्दस्य तावन्तः अर्थाः वर्तन्ते। आत्मार्थः, आत्मीयार्थः, ज्ञात्यर्थः, धनार्थश्च। कथयति इह तु आत्मा आत्मीयवाच्येव गृह्यते। अत्र आत्मा आत्मीयवाची एव गृह्यते, न तु ज्ञातिधनवाची। कुतः? व्याख्यानात् इति अभिप्रेत्य विग्रहवाक्यस्य फलितम् अर्थम् आह द्वे इति। नाम यथा स्वे इत्यस्य विग्रहवाक्यं, यथा स्वम् इत्यस्य विग्रहवाक्यं प्रदर्शितं मूले। एवं खलु। तत्रादौ उक्तं यथा स्वमिति वीप्सायामपि भावः यो यः आत्मा तच्चात्मीयं तद् यथा स्वम्। अतः यः स्वः इत्यपि विग्रहः वक्तुं शक्यते। अश्वपदविग्रहः यः दर्शितः अर्थपरकः व्याख्यात्रा सोऽपि अत्र वक्तुं शक्यते। कृत्स्नश्चासौ स्वश्च यथा वीप्सायामपि भावः वर्तते। अतः एवं खलु। फलितमर्थमाह किं द्वे इति मूले पश्यामः। तत्र उक्तं
तस्मिन् यथा शब्दस्य द्वे क्लीबत्वं च निपात्यते। नाम प्रकृतसूत्रे वस्तुतः कार्यं किं क्रियमाणं वर्तते, मुख्यं कार्यं किम् अस्ति? नाम यथा स्वार्थे, यथा स्वम् इत्यस्य यः अर्थः उक्तः तस्मिन् अर्थे तत्र यथा शब्दस्य द्वे, नाम यथा इति अव्ययं यद् वर्तते तस्य द्वित्वं भवति, क्लीबत्वं च निपात्यते। अतः द्वित्वानन्तरं तस्य नपुंसकत्वं च निपात्यते। नपुंसकलिङ्गत्वं कुतः निपात्यते? तद् अग्रे स्पष्टीभविष्यति। कथयति स्त इति शेषः द्वे, नाम पश्यन्तु मूले तस्मिन् यथा शब्दस्य द्वे स्तः द्वित्वं भवति इति, अपि च क्लीबत्वं च निपात्यते इति वाक्यान्तरं कर्तव्यम् इति व्याख्यातुः अभिप्रायः। कथयति निपातनात् इति भावः, नाम निपातनवशात् एतत् सर्वमपि भवति इति कथयति। अग्रे उदाहरणविषये चर्चा करिष्यते, तत् स्पष्टीभविष्यति। ततः पूर्वं किञ्चित् कथयन्नस्ति। न च नित्यवीप्सयोः इत्येव वीप्सया द्वित्वम् इह सिद्धमिति शङ्क्यम्। कश्चन विचारः, भोः एतत् सूत्रमपेक्षितं वा? नित्यवीप्सयोः इत्यनेनैव द्वित्वं वक्तुं शक्यते खलु, परन्तु तेन न शङ्क्यं, तेनैव द्वित्वम् अत्र सिद्धम् इति न शङ्क्यं। कुतः? द्वित्वविषयस्य शब्दस्य लक्षणया कार्त्स्न्यविशिष्टे वृत्तौ एव वीप्सायाः द्विर्वचनविधानात् इति। नाम द्वित्वविशिष्टस्य शब्दस्य, द्वित्वविशिष्टः यः शब्दः भवति, द्वित्वसहितः यः शब्दः भवति, लक्षणया नाम लक्षणां पुरस्कृत्य कार्त्स्न्यविशिष्टे नाम कार्त्स्न्यसहिते वृत्तौ एव वीप्सायाः द्विर्वचनविधानात्, वीप्सायाः द्विर्वचनविधानात् एतादृशवृत्तौ एव, नाम कार्त्स्न्यविशिष्टे वृत्तावेव वीप्सायाः तत्र द्विर्वचनविधानं कृतं भवति। परन्तु अत्र अन्वयः कथं पङ्क्तेः पश्यन्तु किं कथयति, नाम प्रयोजनं किं कथयति। द्वित्वविषयस्य शब्दस्य लक्षणया कार्त्स्न्यविशिष्टे, अत्र अर्थे इति तर्हि अध्याहार्यम्, अन्यथा वृत्तौ इति तु स्त्रियां भवति खलु, वृत्तिशब्दस्तु पुंसि नास्ति। कार्त्स्न्यविशिष्टे अर्थे वृत्तौ एव वीप्सायाः द्विर्वचनविधानात्। कार्त्स्न्यविशिष्टे अर्थे वृत्तौ, अर्थे इति नापि युज्यते, वीप्सायाः द्विर्वचनविधानात्। अन्यथा नाम इदम् अस्य वाक्यस्य स्पष्टता अग्रिमवाक्यं पठित्वा भविष्यति। अन्यथा सर्वो घटः इत्यादौ सर्वशब्दस्यापि द्वित्वापत्तेरिति भावः। सर्वः घटः इत्यादौ सर्वशब्दस्यापि द्वित्वापत्तेः, नाम सर्वशब्दस्यापि द्वित्वं स्यात्। अतः द्वित्वविषयस्य शब्दस्य लक्षणया कार्त्स्न्यविशिष्टे वृत्तौ एव वीप्सायाः द्विर्वचनविधानात्। नाम कार्त्स्न्यविशिष्टा या वृत्तिः वर्तते, अथवा एवं वक्तव्यम्, अत्र कार्त्स्न्यविशिष्टायां वृत्तौ एव वीप्सायाः द्विर्वचनविधानात्। अन्यथा सर्वो घटः इत्यादौ सर्वशब्दस्यापि द्वित्वापत्तेरिति भावः। नाम सर्वो घटः इत्यत्र सर्वशब्दः अपि द्वित्वं प्राप्नुयात्। सर्वः घटः अथवा सर्वः घटः, यतो अत्रापि कार्त्स्न्यं जायमानं वर्तते, परन्तु तथा न। द्वित्वविषयस्य शब्दस्य एव तत्र लक्षणया कार्त्स्न्यविशिष्टत्वं, नाम सामग्र्यं यदा विवक्षितं भवति तादृश
वृत्तौ नाम तादृशवर्तने गम्यमाने एव वीप्सायाः द्विर्वचनविधानं कृतं भवति इति। एवं खलु। अतः एतज्ज्ञापनार्थं यथा स्वे यथा यथम् इति सूत्रमत्र आरब्धं वर्तते इति अयं कथयन् अस्ति। तत्त्वबोधिनीकारेण अत्र किमपि उक्तं वा पश्यामः। सोर्लुक्चप्राप्त इति योऽयमिति यथा यथं न लोका इति कृत्यवषष्ठी ज्ञाता इति तन्यत् योऽयमात्मा इति पूर्वोदस्येति नपुंसकत्वं च द्वन्द्वशब्दवत् नैव। तेन अस्य सूत्रस्य आरम्भप्रयोजनं तथा स्फुटं न उक्तम्। एतेन तु यद् उच्यमानं वर्तते नाम अस्य सूत्रस्य आरम्भप्रयोजनम् एतत् प्रायः शेखरस्य पङ्क्तिः इत्थमेव साक्षात् लिखिता वा इति भाति। उद्ग्रन्थः अत्र द्रष्टव्यः। अत्र यत् प्रयोजनम् एषः कथयन् अस्ति तत् किञ्चित् तथा सुगमतया बुद्धौ प्रविश्यमानं नास्ति। अतः उद्ग्रन्थः नूनमेव अत्र द्रष्टव्यः स्यात्। प्रश्नस्तु उद्भावितः नाम भोः अत्र नित्यवीप्सयोः इत्यनेनैव द्वित्वं खलु वक्तुं शक्यते। द्वित्वम् इह सिद्धं तेनैव द्वित्वं सिद्धं भवति। अतः प्रकृते द्वित्वं भवितुं नार्हः। प्रकृते किमर्थमिदं सूत्रम् इति तु न शङ्कनीयम्। चेत् अस्य सूत्रस्य आरम्भः यथा स्वे इति अर्थे द्वित्वार्थं भवेत् अन्यार्थे न भवेत् इति अपि सरलतया वयं वक्तुं शक्नुमः इति चिन्तयामि। यथा स्वार्थे यथा शब्दः यः वर्तते तस्य द्वित्वं भवति कर्मधारयवद्भावः भवति। तदेव नपुंसकत्वं चापि अत्र निपात्यते। यथा यथशब्दः अत्र निपात्यते इति भावः। नाम सामग्र्यार्थे गम्यमाने। व्याख्यात्रा तु यत् प्रयोजनमुच्यमानं वर्तते तत्तु इतोपि चिन्तनीयम् इति मम भाति। नाम तेन सम्यगेव उक्तमस्ति परन्तु अस्माभिः स्पष्टतार्थम् उदग्रन्थान् दृष्ट्वा इतोपि तत्र चिन्तनं कर्तव्यम् इति। पुनः एकवारं पश्यामः। द्वित्वविषयस्य शब्दस्य लक्षणया नाम लक्षणां पुरस्कृत्य अत्र विषयः उच्यमानः वर्तते। द्वित्वविषयस्य शब्दः नाम द्वित्वविषयः यः शब्दः वर्तते नाम यस्य शब्दस्य द्वित्वं क्रियते इति अर्थः। लक्षणया कार्त्स्न्यविशिष्टे वृत्तौ एव वीप्सायाः द्विर्वचनविधानात्। पुनः वाक्यस्य साधुत्वे अपि मम कश्चन अत्र सन्देहः। कार्त्स्न्यविशिष्टायां वृत्तौ इति वा वक्तव्यं। वृत्तिशब्दस्तु क्तिन् प्रत्ययान्तत्वात् पुल्लिङ्गे एव खलु स्त्रीलिङ्गे एव खलु। कार्त्स्न्यविशिष्टे वृत्तौ इति कुतः उच्यते? एवं खलु। अथवा कार्त्स्न्यविशिष्टमिति सामान्यतया नपुंसकत्वम् उक्तं। वृत्तौ इति तु स्त्रीत्वमेव विवक्षितम्। अर्थात् नाम सामग्रे युक्तवृत्तिः या वर्तते तत्र वीप्सायाः द्विर्वचनविधानात् नाम तत्र तस्मिन् अर्थे एव द्विर्वचनं भवति। अत्र तु कार्त्स्न्यविशिष्टा वृत्तिः नास्ति क्व यथा यथम् इत्यत्र। अत्र तु यथा स्वार्थः वर्तते। अतः प्रकृते एतस्य सूत्रस्य आरम्भः कृतः वर्तते इति किञ्चित् समन्वयनं कर्तुं शक्यते इति मम भाति। कारणं तु अग्रे उक्तमेव तेन। अन्यथा सर्वो घट इत्यादौ सर्वशब्दस्यापि द्वित्वापत्तेरिति भावः। एतत् सूत्रारम्भद्वारा अयम् एतावान् सिद्धान्तः अत्र ज्ञाप्यमानः वर्तते इति भावः। सम्यक्। विस्तरस्तु अत्र उद्ग्रन्थे एव अनुसन्धेयः इति मम भाति। भवतु। अग्रे अत्र कथयति क्लीवत्वञ्च निपात्यते। क्लीवत्वमिति इत्युक्तं खलु मूले। यथा यथा इति समुदायस्य इति शेषः नाम अस्य क्लीवत्वं निपात्यते। अन्यथा अव्ययत्वात् अलिङ्गत्वं स्यात् इति भावः। अत्र इतोपि नाम क्लीवत्वस्य किं फलं भवति इत्यस्मिन् विषये अपि तत्र चर्चा अग्रे करिष्यते। नाम क्लीवत्वम् अत्र उत्पाद्य किम् अत्र साधयितुम् इष्यते इति अग्रे वक्ष्यते।
तद्वयम् अग्रिमे पाठे द्रक्ष्यामः। अग्रिमः पाठः प्रायः अस्य प्रकरणस्य अन्तिमः पाठः स्यात्। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च द्विरुक्तप्रकरणस्यास्य अस्माकं क्रमे 7मः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।